ஸ்ரீ குருபியோ நமக. ஸ்ரீமதி அம்புஜவல்லி சமேத ஸ்ரீ பூவராக பரபிரம்மணே நமக. ஸ்ரீ வராக கவச்சம். ஆத்யம் ரங்கமிதி ப்ரோக்தம் விமானம் ரங்க சம்யுதம் ஸ்ரீமுஷ்ணம் வேங்கடாத்ரிம் ச சாலகிராமம் ச நைமிஷம். ஆத்யம் ரங்கமிதி ப்ரோக்தம் விமானம் ரங்க சம்யுதம் ஸ்ரீமுஷ்ணம் வேங்கடாத்ரிம் ச சாலகிராமம் ச நைமிஷம். தோயாத்ரிம் புஷ்கரம் சைவ நரநாராயணாஶ்ரமம் அஷ்டௌ மே மூர்த்தயः சந்தி ஸ்வயம் வ்யக்தா மகீதலே. தோயாத்ரிம் புஷ்கரம் சைவ நரநாராயணாஶ்ரமம் அஷ்டௌ மே மூர்த்தயः சந்தி ஸ்வயம் வ்யக்தா மகீதலே. ஸ்ரீசூதக ஸ்ரீருத்ரமுகநிர்ணீத முராரிகுணசத்கதா சந்துஷ்டா பார்வதி பிராக சங்கரம் லோகசங்கரம். ஸ்ரீ பார்வத்யுவாச்ச ஸ்ரீமுஷ்ணேஷஸ்ய மாகாத்ம்யம் வராகஸ்ய மகாத்மனக ஸ்ருத்வா திருப்திர்ன மே ஜாதா மனः கௌதூஹலாயதே. ஸ்ரோத்தும் தத்தேவ மாகாத்ம்யம் தஸ்மாத் வர்ணய மே புனः. ஸ்ரீசங்கர உவாச்ச ஸ்ருணு தேவி பிரவக்ஷ்யாமி ஸ்ரீமுஷ்ணேஷஸ்ய வைபவம் யஸ்ய ஸ்ரவணமாத்ரேண மகாபாபைः பிரமுச்யதே. சர்வேஷாமேவ தீர்த்தானாம் தீர்த்தராஜோபிதீயதே. நித்யபுஷ்கரிணீ நாம்னி ஸ்ரீமுஷ்ணே யா ச வர்த்ததே. ஜாதாஶ்ரமாபகா புண்யா வராகஶ்ரமவாரிணா விஷ்ணோரங்குஷ்ட சம்ஸ்பர்ஷாத் புண்யதா खलु जानवी. விஷ்ணோ சர்வாங்க சம்பூதா நித்யபுஷ்கரிணீ சுபா மகாநதி சகஸ்ரேண நித்யதா சங்கதா சுபா. சக்ருத் ஸ்நாத்வா விமுக்தாகக சத்யோ யாதி ஹரேः பதம். தஸ்யா ஆக்னேய பாகே தூ அஸ்வத்தச்சாயயோதகே ஸ்நானம் கிருத்வா பிப்பலஸ்ய கிருத்வா சாபி பிரதக்ஷிணம் திருஷ்ட்வா ஸ்வேதவராகம் ச மாசமேகம் நயேத்யதி. காலமிருத்யும் விநிர்ஜித்ய ஸ்ரீயாः பரமயாயுதக. ஆதிவ்யாதி விநிர்முக்தோ கிரகபீடா விவர்ஜிதக. புக்த்வா போகானநேகாம்ச மோக்ஷமந்தே व्रजे ध्रुवम्. अश्वत्थमूलेऽर्कवारे नित्यपुष्करिणी तटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः. क्षयापस्मारकुष्ठाद्यैः महारोगैः प्रमुच्यते. वराहकवचं यस्तु प्रत्यहं पठते यदि शत्रुपीडा विनिर्मुक्तो भूपतित्वम् अवाप्नुयात्. लिखित्वा धारयेत् यस्तु बाहुमूले गले तव. भूतप्रेतपिशाचाद्याः यक्षगन्धर्वराक्षसाः शत्रवो घोरकर्माणो ये चान्ये विषजन्तवः. नष्टदर्पा विनश्यन्ति विद्रवन्ति दिशो दश. श्रीपार्वत्युवाच तद्ब्रूहि कवचं मह्यं येन गुप्तो जगत्त्रये सञ्चरे देववन्मर्त्यः सर्वशत्रुविभीषणः. येनाप्नोति च साम्राज्यं तन्मे ब्रूहि सदाशिव. श्रीशङ्कर उवाच शृणु कल्याणि वक्ष्यामि वराहकवचं शुभं येन गुप्तो लभेन्मर्त्यो विजयं सर्वसम्पदम्. अङ्गरक्षाकरं पुण्यं महापातकनाशनं सर्वरोगप्रशमनं सर्वदुर्ग्रहनाशनं विषाभिचारकृत्यादि शत्रुपीडा निवारणं. नोक्तं कस्यापि पूर्वं हि गोप्याद् गोप्यतरं यतः वराहेण पुरा प्रोक्तं मह्यं च परमेष्टिने. युद्धेषु जयदं देवी शत्रुपीडा निवारणं वराहकवचाद् गुप्तो नाशुभं लभते नरः. वराहकवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः. छन्दोऽनुष्टुप् तथा देवो वराहो भूपरिग्रहः. प्रक्षाल्य पादौ पाणी च सम्यगाचम्य वारिणा कृतस्वाङ्गकरन्यासः सपवित्र उदङ्मुखः. ॐ भूर्भुवः सुवरिति नमो भूपतयेऽपि च। नमो भगवते पश्चात् वराहाय नमस्तथा। एवं षडङ्गं न्यासं च न्यसेदङ्गुलिषु क्रमात्। नमः श्वेतवराहाय महाकोलाय भूपते। यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने। स्रवतुण्डाय धीराय परब्रह्मस्वरूपिणे। वक्रदंष्ट्राय नित्याय नमोऽन्तैर्नामभिः क्रमात्। अङ्गुलीषु न्यसेद्विद्वान् करपृष्ठतलेष्वपि ध्यात्वा श्वेतवराहं च पश्चात् मन्त्रमुदीरयेत्। ॐ श्वेतं वराहवपुषं क्षितिमुद्धरन्तं शङ्गारि सर्ववरदाभययुक्तबाहुं ध्याये निजैश्च तनुभिः सकलैरुपेतं पूर्णं विभुं सकलवाञ्छित सिद्धयेजम्। वराहः पूर्वतः पातु दक्षिणे दण्डकान्तकः। हिरण्याक्षहरः पातु पश्चिमे गदयायुतः। उत्तरे भूमिहृत् पातु अधस्ताद्वायुवाहनः। ऊर्ध्वं पातु हृषीकेशो दिग्विदिक्षु गदाधरः। प्रातः पातु प्रजानाथः कल्पकृत्सङ्गमेव तु। मध्याह्ने वज्रकेशस्तु सायाह्ने सर्वपूजितः। प्रदोषे पातु पद्माक्षो रात्रौ राजीवलोचनः। निशीन्द्रगर्वः पातु पातुषः परमेश्वरः। अटव्यामग्रजः पातु गमने गरुडासनः। स्थले पातु महातेजाः जले पात्ववणीपतिः। गृहे पातु गृहाध्यक्षः पद्मनाभः पुरोवतु। जिल्लिकावरदः पातु स्वग्रामे करुणाकरः। रणाग्रे दैत्यः पातु विषमे पातु चक्रभृत्। रोगेषु वैद्यराजस्तु कोलो व्याधिषु रक्षतु। तापत्रयात्तपोमूर्तिः कर्मपाशाश्च विश्वकृत्। क्लेशकालेषु सर्वेषु पातु पद्मापतिर्विभुः। हिरण्यगर्भसंस्तुत्यः पादौ पातु निरन्तरं। गुल्पौ गुणाकरः पातु जङ्गे पातु जनार्दनः। जानु च जयकृत् पातु पातुरु पुरुषोत्तमः। रक्ताक्षो जगणे पातु कटिं विश्वम्भरोऽवतु। पार्श्वे पातु सुराध्यक्षः पातु कुक्षिं परात्परः। नाभिं ब्रह्मपिता पातु हृदयं हृदयेश्वरः। महादंष्ट्रस्तनौ पातु कण्ठं पातु विमुक्तिदः। प्रभञ्जनपतिर्बाहु करौ कामपितावतु। हस्तौ हंसपतिः पातु पातु सर्वाङ्गुलीर्हरिः। सर्वाङ्गश्चिबुकं पातु पात्वेष्टौ कालनेमिका। मुखं तु मधुहा पातु दन्तान् दामोदरोऽवतु। नासिकामव्ययः पातु नेत्रे सूर्येन्दुलोचनः। पालं कर्मफलाध्यक्षः पातु कर्णौ महारथः। शेषशायी शिरः पातु केशान् पातु निरामयः। सर्वाङ्गं पातु सर्वेशः सदा पातु सतीश्वरः। इतीदं कवचं पुण्यं वराहस्य महात्मनः। यः पठेत् शृणुयाद् वापि तस्य मृत्युर्विनश्यति। तं नमस्यन्ति भूतानि भीतासाञ्जलिपाणयः। राजदस्युभयं नास्ति राज्यभ्रंशो न जायते। यन्नामस्मरणाद् भीताः भूतवेतालराक्षसाः। महारोगाश्च नश्यन्ति सत्यं सत्यं वदाम्यहम्। कण्ठे तु कवचं बद्ध्वा वन्द्या पुत्रवती भवेत्। शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तथा। उत्पातदुनिमित्तादि सूचितारिष्टनाशनं। ब्रह्मविद्याप्रबोधं च लभते नात्र संशयः। धृत्वेदं कवचं पुण्यं मान्धाता परवीरः। जित्वा तु शाम्बरीं मायां दैत्येन्द्राणवदीक्षणात्। कवचेनावृतो भूत्वा देवेन्द्रोऽपि सुरारिका। भूम्योपदिष्टकवचधारणान्नरकोऽपि च सर्वावद्योजयी भूत्वा महतीं कीर्तिमाप्तवान्। अश्वत्थमूलेऽर्कवारे नित्यपुष्करिणीतटे वराहकवचं जप्त्वा शतवारं पठेद्यदि अपूर्वराज्यसम्प्राप्तिं नष्टस्य पुनरागमं लभते नात्र सन्देहः सत्यमेतन्मयोदितं। जप्त्वा वराहमन्त्रं तु लक्षमेकं निरन्तरं दशांशं तर्पणं होमं पायसेन घृतेन च कुर्वन् त्रिकालसन्ध्यासु कवचेनावृतो यदि भूमण्डलाधिपत्यं च लभते नात्र संशयः। इदमुक्तं मया देवी गोपनीयं दुरात्मनां वराहकवचं पुण्यं संसारार्णवतारकं महापातककोटिघ्नं भुक्तिमुक्तिफलप्रदं वाच्यं पुत्राय शिष्याय सद्वृत्ताय सुधीमते। श्रीसूतः इति पत्युर्वचः श्रुत्वा देवी सन्तुष्टमानसा विनायकगुहौ पुत्रौ प्रपेदे द्वौ सुरार्चितौ। कवचस्य प्रभावेन लोकमाता च पार्वती य इदं शृणुयान्नित्यं यो वा पठति नित्यशः समुक्तः सर्वपापेभ्यो विष्णुलोके महीयते। इति श्रीवराहकवचं सम्पूर्णं। श्रीगुरुभ्यो नमः। हरिः ओम्।